संवरुणः शं नो वरुणः शं इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तत्परमावीत् आवीर्माम् आवीर्वक्तारम् ॐ शान्ति शान्ति शान्तिः वेदमनुजाचार्योऽन्तेवासिनामनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः आचार्याय प्रियं धनं मागत्य प्रजातन्तु मा व्यवच्छेत्सीः सत्यान्न प्रवदितव्यं धर्मान् प्रवदितव्यं कुशलान् प्रवदितव्यं भूत्यैन प्रवदितव्यं स्वाध्याय प्रवचनाभ्यां प्रमदितव्यं देवपितृकार्याभ्यां न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनि वद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यानि अस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मश्रेयागुंसो ब्राह्मणाः तेषां प्रयासनेन प्रश्वसितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं प्रिया देयं धिया देयं संविदा देयम् अदयदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्शिनः युक्तायुक्ताः अलुषा धर्मकामा स्युः यदा ते तत्र वर्तेरन् तदा तत्र वर्तेताः अताव्यादेषु ये तत्र ब्राह्मणाः सम्मर्शिनः युक्तायुक्ताः अलुषा धर्मकामा स्युः यदा ते तेषु वर्तेरन् तदा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचरितदुपास्यम् शं नो मित्रः शं वरुणः शं नो भगवद्वर्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीमाम् आवीर्वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ श्री चिन्मय सद्गुरवे नमः ॐ
चिन्मय सद्गुरवे नमः। ॐ श्री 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 चिन्मय सद्गुरवे नमः। Now, graduates, please turn your tassels from the right side to the left side of your graduation caps. Please join me in congratulating the graduating class of 2024. Yeah.